त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्राः शनिराहुकेतवा सर्वे ग्रह शान्तिकरा भवन्तु। ॐ यं ब्रह्मा वरुणेन्द्ररुद्रमरुता स्तुवन्ति देवैस्तवै वेदैः साङ्कपदाक्रमोपनिषदैः गायन्ति यां श्यामगा ध्यानावस्थितद्गतेन मनसा पश्यन्ति यां योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। मनोजवं मारुततुल्यवेगं।